अस्ति किन्तु धनं नास्ति। माता, सर्वे जनाः संस्कृतम् एव वदन्ति। आम्, अरे चैतन्यः, किं त्वं जानासि? बेलगावी नगरे सत्संस्कार अंतरराष्ट्रीय विद्यालये अपि विद्यार्थी संस्कृत पठन्ति। वयं तत्र अपि गच्छावः। चलतु चलतु। शुभ सायंकाल महोदय, नमो नमः। शुभ सायंकाल छात्राः, कथम् अस्ति सर्वे? सर्वे कुशलम् अस्ति। आमाम्, तव नाम किम् अस्ति? मम नाम साई अस्ति। आम्।